वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं। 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 वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं
वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं
वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं वन्दे वाच्युतलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीयं यशस्विनीं